श्रीगुरुभ्यो नमः। हरिः ओम्। सोमस्य मातवसं वक्ष्यग्ने वह्निं चकर्थविदथे यजध्यै देवां अच्छादीद्यद्युञ्जे अद्रिं शमाये अग्ने तन्नवञ्जुषस्वा प्राञ्चै यज्ञं च कृमवर्धताङ्गी समिद्भिरग्निन्नमसा दुवस्यन्न दिवशशासुर्विदथा कवीनां गृत्साय चित्तवसे गातुमीशुः मयो दधे मे धीरः पूतदक्षो दिवस्सु बन्धुर्जनुषा पृथिव्याः अविन्दन्नुदर्शतमप्सु वान्तरदेवासो अग्निमपसि स्वसॄणाम् अवर्धयन् सुभगं सप्तयभ्यश्वेतं च ज्ञानमरुषं महित्वा शिशुन्न जातमभियारुदश्वा देवासो अग्निञ्जनीमन्वपुष्यन्न शुक्रेभिरङ्गैरज आततन्वान् क्रतुं पुनानः कविभिः पवित्रैः शोचिर्वसानः पर्यायुरपां श्रियो मिमीते बृहतीरनूनाः वौराजासीमनदतीरदब्धा दिवो यव्भिरवसाना अनग्नाः सना अत्र युवतयः सयो नीरे कङ्गरभं दधिरे सप्तवाणीः सीर्णा अस्य संहतो विश्वरूपाघृतस्य योनौ स्रवथे मधूनाम् अस्थुरत्र धेनवः पिन्वमानामहीदस्मस्य मातरा समीची बभ्राणसूनो सहसो व्यद्यौ दधानः शुक्रारभसा वपुंषि श्चोतन्ति धारामधूनो घृतस्य वृषा यत्र वावृधे काव्येन पितुश्चिदूधर्जनुषा विवेदव्यस्य धारा सृजद्विधेनाः गुहाचरन्तं सखीभिः शिवेभिर्दिवो यव्भिर्न गुहा बभूव पितुश्च गर्भं जनितुश्च बभ्रे पूर्वीरेको अधयत्पीप्यानाः वृष्णे सपत्नीषु च ये सबन्धू उभे अस्मै मनुष्ये निपाहि उरौ महां अनिबाधे ववर्धापो अग्नियशसः संहि पूर्वीः हृदस्य योना वशयद्दमो नाजामीनामग्निरपसि स्वसॄणाम् अक्रोनबभ्रिः समिथो महीनान्दिदृक्षे यस्सूनवेभा रुचिकः उदुश्रिया जनिता योजजानापाङ्गर्भो नृतमो यव्वो अग्निः अपाङ्गर्भं दर्शतमोषधीनां वना जजान सुभगाविरूपम् देवासश्चिन्मनसा संहि जग्मुः पनिष्ठं जातं तव सन्दुवस्यन्न बृहन्त इद्भानवो भारुजीकमग्निं सचन्त विद्युतो न शुक्राः गुहेव वृद्धं सदसि स्वे अन्तरपार ऊर्वे अमृतं दुहानाः ईळे चत्वा यजमानो हविर्भिरीळे सखित्वं सुमतिन्निकामः देवैरवो मिमीहि सञ्चरित्रे रक्षा च नोदम्येभिरनीकैः उपक्षेतारस्तव सुप्रणीतेऽग्ने विश्वा निधन्या दधानाः सुरेतसा श्रवसा तुञ्जमाना अभिष्यामभृतनायूं व्रदेवान आदेवानां भवः केतुरग्ने मन्द्रो विश्वानि काव्यानि विद्वान् प्रतिमर्ताम् अवासयोदमो न अनुदेवान् रथिरो यासि साधन्न निदूरोणे अमृतो मर्त्यानां व्राजा ससादविदथानि साधन्न घृतप्रतीक उर्व्या व्यद्यौदग्निर्विश्वानि काव्यानि विद्वान् आनो गहि सख्येभिः शिवेभिरं महान् महीभिरूतिभिः सरण्यन्नः अस्मे रयिं बहुलं सन्तरुत्रं सुवाचं भागयशसं कृधीनः एताते अग्ने जनिमासनानि प्रपूर्व्यायनूतनानि वोचम् महान्ति वृष्णे सवनाकृते मा जन्मन्निहितो जातवेदाः जन्मन्निहितो जातवेदा विश्वामित्रेभिरिध्यते अजस्रः तस्य वयं सुमतो यज्ञस्यापि भद्रे सौ मनसे स्याम इमं यज्ञं सहसा वन्त्वन्नो देवत्राधेहि सुक्रतोरराणः प्रयंसिहोतर्बृहतीर्षो नोऽग्ने महिद्रवीणमायजस्वा
इळामग्ने पुरुदंसं सनिङ्गोश्चश्वत्तमं हवमानाय साधा स्यान्न सूनुस्तनो यो विचावाग्ने साते सुमतिर्भूत्वस्मे हरिः ओम्।